अस्मिन् श्रीमद्भगवद्गीता उत्सव समारोप समारंभे विविध भाषाजनाः सम्मिलिताः। कर्नाटकदेशे कन्नडभाषा, आन्ध्रदेशे तेलुगुभाषा एवं इस्कान् प्रदेशेषु आङ्ग्लभाषा इति बहुभाषा सम्मेलनं गीतोत्सवमध्ये सञ्जातम्। अतः मातृभाषायां किञ्चित् वदामि। सर्वभाषाणां मूलं संस्कृतं। कन्नडभाषायाः, तेलुगुभाषायाः, आङ्ग्लभाषायाः सर्वभाषाणां जननी संस्कृतम्। अतः संस्कृतभाषा सर्वसम्मतभाषा। विश्वभाषा। सर्वाः भाषाः संस्कृतभाषया सञ्जाताः। न केवलं भारतीयभाषा परन्तु आङ्ग्लभाषा अपि संस्कृतभाषया सञ्जाता। संस्कृतभाषायाः पिता आङ्ग्लभाषायां फादर्, संस्कृतभाषायाः माता आङ्ग्लभाषायां मदर्, संस्कृतभाषायाः भ्राता आङ्ग्लभाषायां ब्रदर्, संस्कृतभाषायाः स्वसा आङ्ग्लभाषायां सिस्टर्, संस्कृतभाषायाः सूनुः आङ्ग्लभाषायां सन्। पिता फादर्, माता मदर्, भ्राता ब्रदर्, स्वसा सिस्टर्, सूनु सन्। एवं संस्कृतभाषा विश्वभाषा, सर्वभाषाणां मूलम्। अन्याः भाषाः प्रादेशिकभाषाः। कन्नडभाषा, तेलुगुभाषा राज्यभाषा वर्तते। हिन्दीभाषा राष्ट्रभाषा। आङ्ग्लभाषा अन्ताराष्ट्रीयभाषा। परन्तु संस्कृतभाषा अन्तर्लोकीयभाषा। परलोके अपि संस्कृतभाषा वर्तते। स्वर्गलोके अपि संस्कृतभाषा देवभाषा वर्तते। अतः संस्कृतभाषा विश्वभाषा, पवित्रभाषा, वेदभाषा, गीताभाषा। भगवद्गीता संस्कृतभाषायां वर्तते। वस्तुतः श्रीकृष्णः अर्जुनः हिन्दीवाला, हिन्दीभाषा उत्तरभारते वर्तते। परन्तु भगवद्गीता उपदेशः संस्कृतभाषायां वर्तते। भगवद्गीता भगवान् ने कहा इति नास्ति, अर्जुन ने कहा इति नास्ति। भगवान् उवाच अर्जुन उवाच इति संस्कृतभाषायां भगवद्गीता वर्तते। अतः संस्कृतभाषा पवित्रभाषा, श्रेष्ठभाषा, पावनभाषा। अतः संस्कृतभाषायां गीतोत्सव समारोप समारंभ विषये किञ्चित् वदामः। अस्मिन् दिवसे गीतोत्सव एकमासपर्यन्तं बृहद्गीतोत्सवः गीताचार्यसन्निधौ प्रवृत्तः। एकमासपर्यन्तं भगवद्गीताविषये अनेके कार्यक्रमाः सञ्जाताः। समग्रपर्यायः विश्वगीतापर्यायः इति भगवद्गीता प्रचारार्थं पर्यायः सङ्कल्पितः। अतः तादृशविश्वगीतापर्यायं कोटिगीतालेखनयज्ञः इति 1 कोटिजनैः भगवद्गीतालेखनयज्ञः समर्पितः वर्तते। लक्षकण्ठगीता इति 1,00,000 भगवद्गीता पठनञ्च कृतं वर्तते। अस्माकं देशस्य प्रधानी श्री नरेन्द्र मोदी महोदयः लक्षकण्ठगीता पारायणे भागं स्वीकृतवान्। अतः विश्वगीता प्रचारः
विश्वगीतापर्यायं संकल्पितः पर्याये संकल्पितः सम्पूर्णः इति अस्माकम् आशयः। अस्मिन् समारोपसमारम्भे पवनकल्याणमहोदयः आगत्य कल्याणोत्सवं करोति। अतः कल्याणोत्सवः मङ्गलोत्सवः। मङ्गलोत्सवार्थं कल्याणपुरुषः आन्ध्रप्रदेशात् आगतः इति अयं गीतोत्सवः अत्यन्तं सम्पूर्णः अर्थपूर्णः इति वयं भावयामः। अस्माकं श्रीकृष्णः पवनप्रतिष्ठितः कृष्णः। श्रीमध्वाचार्याः वायु अवताराः। श्रीमध्वाचार्याः वायु अवताररूपेण तृतीय अवताररूपेण भूमौ आगत्य द्वारकातः श्रीकृष्णं स्वीकृत्य अत्र प्रतिष्ठां कृतवन्तः। अतः उडुपि श्रीकृष्णः पवनप्रतिष्ठितः श्रीकृष्णः। तादृश पवनप्रतिष्ठित श्रीकृष्ण दर्शनार्थम् अस्माकं गीतोत्सव समारोप समारम्भार्थं पवनकल्याण आगमेन अयं विश्वकल्याणम् आसीत् इति वयं भावयामः। श्रीकृष्णः यत्र यत्र भक्तः वर्तते तत्र भक्तम् आकर्षणं कृत्वा अनुग्रहं करोति। कृष्णस्य अर्थ एव आकर्षणम् इति। कर्षति इति कृष्णः। कृष्णः सर्वान् भक्तान् आकर्षति। अतः अस्माकं कृष्णः आन्ध्रप्रदेशस्थ पवनकल्याणस्य आकर्षणं कृत्वा अत्र समाहूय अनुग्रहं कृतवान्। ये ये सनातनधर्मरक्षणार्थं विशेषसेवां कुर्वन्ति श्रीकृष्णः तेषाम् इन्विटेशन् प्रेषयति, आगच्छतु इति। अस्माकं नरेन्द्रमोदी महोदयः सनातनधर्मरक्षणार्थं भगवद्गीतारक्षणार्थं विशेषकार्यं करोति। अतः नरेन्द्रमहोदयस्य इन्विटेशन् श्रीकृष्णेन दत्तम्। एवं पवनकल्याणमहोदयश्च सनातनधर्मरक्षणार्थं हिन्दूधर्मरक्षणार्थं विशेषकार्यं विशेषप्रयत्नं करोति। अतः श्रीकृष्णः तस्यापि इन्विटेशनम् आमन्त्रणं दत्तवान्। तम् आहूय विशेष अनुग्रहं कृतवान्। भगवद्गीता उत्सव समारोप समारम्भे भगवद्गीता सन्देशः न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। कृष्णः वदति कल्याणकर्ता सर्वदा वर्धते, तस्य कापि हानिः नास्ति। न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति इति भगवद्गीतायाः सन्देशः। तस्य दृष्टान्तः पवनकल्याणः। सः कल्याणकृत् वर्तते, एवं प्रतिदिनं वर्धते च। तस्य जनप्रियता प्रतिदिनं वर्धते। अतः गीता आशय प्रतिमूर्तिः अस्माकं पवनकल्याणमहोदयः अत्र आगतः इति महान् सन्तोषः। अस्मिन् सन्दर्भे तिरुपति देवालयस्य प्रतिनिधयः एवं विश्वसंस्था कृष्णसंस्था इस्कान् संस्थायाश्च प्रतिनिधयः आगत्य एतादृश विश्वगीता समारम्भम् अत्यन्तम् अर्थपूर्णं कृतवन्तः। तेषां सर्वेषाम् अभिनन्दनम् अस्मिन् सन्दर्भे वयं कुर्मः। भगवद्गीता सन्देशप्रसारार्थम् अयं कार्यक्रमः सार्थकः इति अस्माकम् आशयः वर्तते। भगवद्गीता यदि किञ्चित् अधीता तेन सर्वमपि ज्ञानं प्राप्तं भवति। श्रीमध्वाचार्याः वदन्ति यदि भगवद्गीता अधीता किमन्यैः शास्त्रविस्तरैः। भगवद्गीता अध्ययनेन सर्वशास्त्र अध्ययनं भवति इति। तादृश गीता उपदेशः अस्मिन् काले अत्यन्तम् आवश्यकः वर्तते। अस्मिन् जगति महती समस्या
टेन्शन् समस्या वर्तते. टेन्शन् प्रतिदिनं वर्धते. जनानां मनसि प्रतिदिनं टेन्शन् वर्तते. मोबैल् आगमनार्थं टेन्शन् द्विगुणम् आसीत्, डबल् आसीत्. सर्वजनानां टेन्शन् प्रतिदिनं वर्धते. तस्य सूक्तपरिहारः भगवद्गीता अध्ययनं. यदि भगवद्गीता अध्ययनं भवति टेन्शन् गच्छति. अतः अस्मिन् टेन्शन् युगे भगवद्गीतायाः आवश्यकता अत्यन्तं वर्तते. भगवद्गीता सर्वजनानाम् उपयोगिनी वर्तते. सर्वविश्वस्तजनानां भगवद्गीता अत्यन्तम् आवश्यकी वर्तते. भगवद्गीता न मतीयग्रन्थ, न हिन्दूमतीयग्रन्थ. भगवद्गीता सर्वसन्मतिग्रन्थ, सर्वजनानां सन्मतिं ददाति. अतः तादृशभगवद्गीताप्रचारः अत्यन्तम् आवश्यकः इति कारणेन अस्माकं पर्यायनिमित्तेन गीताप्रचारं बृहद्रूपेण कृतः.